संस्कृत एपीजी पाठशालायां समागतानां सर्वेषां स्वागतं व्याहरामि। सर्वप्रथमम् आत्मानं परिचयं प्रस्तौमि भवतां सर्वेषां पुरतः। मम नाम रमाकान्त पाण्डेयः, अहं काशीतः समागतोऽस्मि। सम्प्रत्यहं काशी हिंदू विश्वविद्यालये व्याकरण विभागे सहायकाचार्यपदे नियुक्तोऽस्मि। तत्र अस्यां पाठशालायां विशिष्टं विषयम् अध्येतुं वयमत्र समागताः। तत्र स्फोटविषये अस्माभिः अध्ययनं करणीयं। तत्र स्फोटस्य अष्टभेदाः इति अस्माभिः प्रतिपादिताः। अष्टसु स्फोटेषु सर्वप्रथमं तावत् त्रयः भेदाः भवन्ति। वर्णस्फोटः, पदस्फोटः, ततो वाक्यस्फोटः इति क्रमः तावद् आरोहक्रमः अस्माभिः तत्र निश्चितः। अवरोहक्रमे वाक्यस्फोटः, पदस्फोटः, वर्णस्फोटः इति अवरोहक्रमः। तर्हि आरोहक्रमानुसारं वयं तत्र अध्ययनं कुर्मः। यतोहि अवरोहक्रमस्तावत् वक्तुः कृते भवतीति मे मतिः। यः लक्षणैकचक्षुष्कः भवति, सर्वाण्यपि लक्ष्यानि जानाति, सः लक्षैकचक्षुष्कः। यह केवलं लक्षणं जानाति, लक्षणं यत् कथयति तदनुसारं लक्ष्यं साधयति, सः लक्षणैकचक्षुष्कः भवति। तर्हि द्वावपि वैयाकरणौ भवतः एकः लक्षैकचक्षुष्कः, एकः लक्षणैकचक्षुष्कः। लक्षैकचक्षुष्कः आचार्यः स्फोटभेदक्रमः यः शास्त्रे निश्चितः तं क्रमं तावत् अनुसरति। लक्षैकचक्षुष्कः कथयति, यतोहि तस्य कृते अवरोहक्रमः निश्चितः अस्ति। अवरोहक्रमानुसारं लक्षैकचक्षुष्कः स्फोटभेदान् निर्धारयति। सर्वप्रथमं तेषां मते वाक्यस्फोटः, तदनन्तरं पदस्फोटः, तदनन्तरं वर्णस्फोटः। किन्तु वयं लक्षैकचक्षुष्काः न भवामः, अपि तु लक्षणैकचक्षुष्काः वयं स्मः। तस्मात् तदनुसारं स्फोटभेदपरिकल्पना अस्माभिः क्रियते। तर्हि आरोहक्रमानुसारं सर्वप्रथमं स्फोटेषु प्रथमः स्फोटः वर्णस्फोटः भवति, ततः पदस्फोटः भवति, ततः वाक्यस्फोटः भवति। एतत् क्रमानुसारम् अद्य कक्षायां वाक्यस्फोट विमर्शः इति शीर्षकम् आश्रित्य वाक्यस्फोटविषये अध्ययनं कुर्मः। वाक्यस्फोटः कः अस्ति? वाक्यञ्च सः स्फोटः वाक्यस्फोटः। यद् वाक्यं स एव स्फोटः, यश्च स्फोटः सः वाक्यत्वेन विवक्षितः। एवं क्रमेण वाक्यस्फोटः तावत् व्याख्यातो भवति। सर्वेष्वपि स्फोटेषु अयं स्फोटः मुख्यः। अतएव मंजूषायां भगवान् नागेशभट्टः वाक्यस्फोटस्य मुख्यत्वं प्रतिपादयति। सर्वप्रथमं वाक्यस्फोटनिरूपणप्रसङ्गे स्फोटनिरूपणप्रसङ्गे वा स्फोटस्वरूपं विविच्य ततः तद्भेदान् निर्धार्य तद्भेदेषु वाक्यस्फोटस्य मुख्यत्वं तैः प्रतिपादितं। तस्मात् सः वक्ति वाक्यस्फोटो मुख्यः। लोके तेनैव निराकाङ्क्ष अर्थ प्रतीति जनकत्वात् अयं हेतुः निराकाङ्क्ष अर्थ प्रतीति जनकत्व रूपो हेतुः पदेन विद्यते, प्रकृति प्रत्ययेन विद्यते।
निराकांक्ष अर्थ प्रतीति जनकत्व रूप हेतु केवल वाक्ये एव स्थिति। तस्मात् एतद्धेतुना वाक्यस्फोटे मुख्यत्वम् अस्माभिः अनुमीयते, साध्यते। तर्हि प्रधानः मुख्यत्वं नाम प्रधानत्वम्। अयं स्फोटः सर्वेषु स्फोटेषु प्रधानीभूतः स्फोटः। यतोहि पदप्रयोगः अस्माभिः क्रियते। रामः यदि पदप्रयोगः क्रियते, घटः पटः, तदा निराकांक्ष अर्थ प्रतीति जनकत्वं तस्य पदस्य पार्श्वे नास्ति। तत्पदं निराकांक्ष प्रतीति नैव जनयति, न वा जनयितुं समर्थं भवति इति कृत्वा पदस्य मुख्यत्वं प्रधानत्वं स्फोटेषु नास्ति हेतोरभावात्। यतोहि पदप्रयुक्ते क्रियायाः कारकस्य वा कर्मणः विशेषणस्य वा आकांक्षा भवति। घटः इत्युक्ते अस्ति, भवति, उत्पद्यते, वर्तते इत्यादि अनेकासां क्रियाणां तावत् आकांक्षा वरीवर्ति। तर्हि आकांक्षासत्वेन एतस्य पदस्य अर्थप्रत्यायकस्य पदभूतस्य स्फोटस्य मुख्यत्वं नास्ति। किन्तु यदि वाक्यप्रयोगः अस्माभिः क्रियते, देवदत्तः ओदनं पचति, देवदत्तः ग्रामं गच्छति इति वाक्यम्, एतस्य वाक्यस्य प्रयोगः क्रियते, तदा सद्यः एव लोके पामराणां कृते अर्थप्रतीतिः सद्यः भवति। न तावत् तेषां मनसि काचित् आकांक्षा उदेति। निराकांक्ष अर्थज्ञानम्, अर्थविषयकः बोधः पामरैः क्रियते, तस्य अर्थज्ञानं भवति। तस्मात् निराकांक्ष अर्थप्रतीति जनकत्वं स्वरूपसम्बन्धेन वाक्यस्फोटे तिष्ठति। एतावता अनेन हेतुना एतत् मुख्यत्वं प्रसाद्य अनुमानस्वरूपम् एतद्विषये नागेशभट्टः वक्ति। सः अनुमानप्रयोगं करोति। वाक्यस्फोटः मुख्यः निराकांक्ष अर्थप्रतीति जनकत्वात्, निराकांक्ष अर्थप्रतीतेः सत्वात् इति अनुमानप्रयोगः तैः कृतः। एतस्मिन् अनुमाने वाक्यस्फोटः तावत् पक्षः, मुख्यत्वं तावत् साध्यं, निराकांक्ष अर्थप्रतीति जनकत्वम् इति हेतुः इति अनुमानेन, अनुमानप्रमाणेन सर्वप्रथमं त्रिषु स्फोटेषु वाक्यस्फोटस्य मुख्यत्वं तैः प्रसादितं। पुनः वाक्यस्फोटस्य मुख्यत्वं प्रसाद्य अयं स्फोटः इति कथम् अस्ति इत्यपि विचारः कर्तव्यः। किमर्थं वाक्यस्फोटः वैयाकरणैः स्वीक्रियते? पदः अर्थं प्रत्यायति। पदः इति इत्यस्य तात्पर्यं पद्यते, बोध्यते अनेन बोधकः शब्दः। किन्तु अस्माकं मते यत् सुबन्तं पदं, तत्पदं यदि अर्थं प्रत्यायति, तथैव अन्यस्मिन्नपि दर्शने, न्यायादिदर्शनेऽपि सुबन्तं सक्तं वा पदम् अर्थं बोधयति। तस्मात् अर्थप्रत्यायकत्वेन, अर्थबोधकत्वेन पदस्य वाचकत्वं सर्वैः स्वीक्रियते। पदं वाचकं। किन्तु अस्माकं मते सखण्डम् अखण्डं वा इत्यादि विचारः अधिकः। अन्यस्मिन् मते केवलं ध्वन्यात्मकस्य पदस्य तावत्, अनित्यस्य पदस्य तावत् कल्पना वर्तते इति। तस्मात् यथा पदम् अर्थं बोधयति तथैव वैयाकरणः कथयति, तथैव वाक्यमपि विशिष्टं तावत् अर्थं प्रत्यायति। पदपदार्थ विशिष्ट वैशिष्ट्यावगाहि ज्ञानं पदवत् वाक्यं बोधयति। तस्मात् वाक्येन अर्थस्य प्रकाशनात् वाक्यस्फोटोऽपि स्वीकर्तव्यः। वाक्येऽपि वाक्यार्थनिरूपिता शक्तिः विद्यते। यथा पदे पदार्थनिरूपिता वृत्तिः,
तथैव वाक्ये वाक्यार्थ निरूपिता वृत्तिः अवश्यं स्वीकर्तव्या इति वैयाकरणानां राद्धान्तः। अन्यैः दार्शनिकैः वाक्यार्थ निरूपिता शक्तिः वाक्ये अस्तीति नैव स्वीकुर्वन्ति दार्शनिकाः, किन्तु वैयाकरणाः एकं विचित्रं तत्त्वं स्वीकुर्वन्ति यत् वाक्यार्थः वाक्यशक्त्या तावदागच्छति, किन्तु अन्येषां दर्शनानां मते, दर्शनविचारकाणां मते वाक्यार्थः वाक्यशक्त्या नैव आगच्छति, पदशक्त्यैव आगच्छति, पदशक्त्या पदार्थः आगच्छति, वाक्ये शक्तिः एव नास्ति। तर्हि वाक्यार्थस्य प्रतीतिः आकाङ्क्षया भवति, शब्दमर्यादया भवति। न हि वाक्यार्थः वाक्यशक्त्या उपस्थापितः, पदशक्त्या उपस्थापितानां पदार्थानां मध्ये यद् विशिष्टवैशिष्ट्यावगाही बोधः सः बोधः आकाङ्क्षया तावत् अवगम्यते इति अन्येषां वाक्यसन्दर्भे आचार्याणां विचारः वर्तते। अतएव गदाधरभट्टः व्युत्पत्तिवादस्य प्रतिज्ञावाक्ये एवं प्रतिजानाति शाब्दबोधे चैकपदार्थे अपरपदार्थस्य संसर्गः संसर्गमर्यादया भाषते इति नैयायिकानां सिद्धान्तः, नव्यनैयायिकानां, प्राचीननैयायिकानां। तर्हि शाब्दबोधे चैकपदार्थे अपरपदार्थस्य संसर्गः, एकपदार्थे अपरपदार्थस्य यः संसर्गः स संसर्गः एव वाक्यार्थः इति दर्शनसिद्धान्तः वर्तते इति। तर्हि यथा देवदत्तः ओदनं पचति इत्यत्र देवदत्तपदार्थस्य पचति पदार्थेन सह आख्यातार्थेन सह वा यः संसर्गः भवति सः संसर्गः आकाङ्क्षया आगच्छति, संसर्गमर्यादया आगच्छति इति तेषां सिद्धान्तः। किन्तु अस्माभिरुच्यते संसर्गः अपि वाक्यार्थः। यथा पदार्थः पदेन आगच्छति तदा पदार्थानां परस्पर यः संसर्गः सः संसर्गेण सम्बद्धः यः विशिष्टः अपूर्वः तावत् वाक्यार्थः सः वाक्यार्थः वाक्यशक्त्या आगच्छति। तर्हि वाक्यशक्त्या वाक्यार्थबोधस्य सत्वात् वाक्यमपि अर्थवत् भवति। अतएव अस्माभिः वाक्यस्फोटः स्वीक्रियते। तत्र वाक्यस्फोटे भगवतः पाणिनेः सम्मतिः अस्ति न वा इत्यत्रापि विचारः कर्तव्यः, अध्ययनं करणीयं। यतोहि सः मौलिकः आचार्यः पाणिनिः। अस्माकं सर्वेषु विचारेषु ते मूलभूताः आचार्याः भवन्ति। तर्हि मूलभूतानाम् आचार्याणाम् अभिमतिः वाक्यस्फोटे अस्ति न वा इत्यपि चिन्तनम् अस्माभिः करणीयम्। यतोहि वाक्यस्फोट निष्कर्षः प्रचलति। तर्हि एतद् विचारप्रसङ्गे अवश्यम् इदम् आगच्छति यत् वाक्यस्फोटे आचार्यस्य पाणिनेः सम्मतिः विद्यते एव। कथं? यदि वाक्यार्थोपस्थापकं वाक्यं शक्तिमत् न स्यात्, देवदत्तः ओदनं पचति, देवदत्ताभिन्नकर्तृवृत्ति ओदनकर्मक विक्लित्यनुकूलः वर्तमानकालिकव्यापाररूपः यः वाक्यार्थः, तादृशवाक्यार्थ उपस्थापकम् इदं वाक्यं, शक्त्या उपस्थापकम् इदं वाक्यं। यदि अत्र शक्तिः न स्यात् वाक्ये, वाक्यार्थोपस्थापिका शक्तिः, वाक्यार्थनिरूपिता वृत्तिः यदि वाक्ये न स्यात्, तर्हि भगवता भाष्यकारेण वा भगवता पाणिनिना वा कृतद्धिसमासाश्च इत्यस्मिन् सूत्रे समासग्रहणस्य नियामकत्वं नियमार्थत्वं यत् अभिप्रेतं भगवता सूत्रकारेण तत् सूत्रकार्यस्य तात्पर्यं तावद् व्यर्थं स्यात्। यद्यपि सूत्रकृता कंठरवेण समासग्रहणस्य नियमार्थत्वं नैव प्रतिपादितं, किन्तु सूत्रकार्यमेव तात्पर्यं भगवान् भाष्यकारः विस्फोरयति।
यतो हि यथोत्तरम मुनीनां प्रामाण्यम, उत्तरोत्तर मुन्यभिप्रेते अर्थे पूर्व पूर्व आचार्याणां तात्पर्यम अस्माभिः निश्चीयते, अन्यथा पूर्वाचार्याणां तावत् भ्रमत्वम् आगच्छेत्, अप्रामाण्यम् आगच्छेत्। अतः उत्तरोत्तरैः आचार्यैः सूत्रस्य यज्जत् तात्पर्यं तावत् अभिप्रेतं निश्चितं, तस्मिन् तस्मिन् तात्पर्ये पूर्व पूर्व आचार्याणां मूलभूतानाम् आचार्याणाम् उत्तरोत्तराभिप्रेतर्थे अवश्यं तेषां तात्पर्यम् इति यथोत्तर मुनीनां प्रामाण्यम् इत्यस्य वचनस्य स्वारस्यम्। एतत् स्वारस्येन अस्माभिः निश्चीयते यद् वाक्यार्थ निरूपिता शक्तिः वाक्ये अस्ति, अन्यथा उत्तरोत्तरैः आचार्यैः भाष्यकारैः समासग्रहणस्य जन्यमार्थत्वं प्रतिपादितं, नियमार्थत्व प्रतिपादने पूर्वाचार्याणां तात्पर्यं, तत्पूर्वाचार्याणां तात्पर्यं सर्वथा अनुपपन्नं स्यात्, नियमार्थत्वं भज्येत। तस्मात् अवश्यं वाक्यार्थे उपस्थापकं, वाक्यार्थ निरूपिता वाक्ये वाक्यार्थोपस्थापकं वा वाक्ये वृत्तिः तावत् निश्चीयते। अस्मादेव कारणात् ध्येयं यत् राज्ञः पुरुषः इति लौकिकं तावत् राजनगस्पुरुषो इत्यलौकिकं वाक्यद्वयं, समासार्थं लौकिकम् अलौकिकं वाक्यं कल्पते। तर्हि राजनगस्पुरुषो इति अलौकिकं यद् वाक्यं, राज्ञः पुरुषः यत् लौकिकं वाक्यं, तर्हि अवश्यं लौकिकस्य वाक्यस्य वा अलौकिकस्य वाक्यस्य वा प्रातिपदिक संज्ञा अर्थवत् सूत्रेण सिद्धा, तदर्थं समासग्रहणं नास्ति। कथं? यत् राजनगस्पुरुषो यद्यलौकिकं वाक्यं लौकिकार्थबोधकं तत् प्रातिपदिकं कथमस्ति? धातुभिन्नम् इदं वाक्यम् अलौकिकं, प्रत्ययभिन्नम् अपि इदं वाक्यं, प्रत्यांत तदादिभिन्नमपि इदं वाक्यं, किन्तु अर्थवत् वाक्यं कथमस्ति? अर्थपदेन वृत्तिमत् वाक्यं गृहीतव्यं, वृत्तिः तत्र गृहीतव्या। किन्तु यदि वाक्यार्थ निरूपिता राज पदार्थ निरूपितं यत् सत्वं तद् विशिष्टः यः पुरुषः, राज निरूपित सत्ववान् यः पुरुषः, राज विशिष्टः यः पुरुषः, एवं भूतः यः विशिष्ट वैशिष्ट्यावगाही भूतः वाक्यार्थबोधः, तदर्थ निरूपिता शक्तिः यदि राजनगस्पुरुषो इत्यत्र नास्ति, तर्हि तस्य वाक्यस्य निरर्थकत्वेन वृत्तिमत्वाभावेन अर्थवत् सूत्रेण प्रातिपदिकत्वं न सिद्धं। तस्मात् तस्य प्रातिपदिकत्व सिद्ध्यर्थं प्रातिपदिक संज्ञा विधानार्थं कृतद्धिः समासाश्चेत्यस्मिन् सूत्रे समासग्रहणस्य तावत् सार्थक्यम् आवश्यकं, न तु व्यर्थं। व्यर्थे सति विधिः नियमाय कल्पते, समास संज्ञा विधानं व्यर्थमेव नास्ति। तर्हि समासस्य नियमार्थत्वं यत् भाष्यकृता प्रतिपादितं, यस्मिन्नर्थे सूत्रकारस्यापि तात्पर्यम् अस्माभिः निश्चितं, तत् सूत्रकारीयं तात्पर्यं भाष्यकारीयं च व्याख्यानं सर्वथा निर्मूलं स्यात्। अतः तत्र एतत् सामर्थ्यात् समासग्रहण नियमार्थमूलक सूत्रकारीय तात्पर्यात् भाष्यकारीय व्याख्यानात् अस्माभिः वाक्यस्फोटः स्वीक्रियते। वाक्यं तावत् वाचकम् इति स्वीक्रियते, वाक्यं तावत् अर्थप्रकाशकम् इति स्वीक्रियते। स्फोटः इत्यस्य अर्थः वाचकः अर्थप्रकाशकः, वाक्यस्यापि अर्थप्रकाशकत्वं स्वीक्रियते तत्तात्पर्यवशात्। तस्मात् निश्चितं जातं यत् वाक्यस्फोटः वैयाकरणैः अवश्यं स्वीकर्तव्यः। एतत् तावत् सूत्रकार्यं तात्पर्यम् आगतं। किन्तु वाक्यस्फोट प्रसंगे वाक्येपि केचन अंशाः अस्माभिः पठनीयाः। किं वाक्यं भवति, वाक्यविषये कानि कानि मतानि सन्ति, कियन्ति वाक्यानि भवन्ति, एतत् सर्वमपि अस्माभिः अध्येयम् इति धिया सर्वप्रथमं वाक्यस्वरूप विषये पुनः मौलिकम् आचार्यं भगवन्तं पाणिनिम् आम् स्मरामि। यत् भगवान् पाणिनिः
कीदृशं वाक्यस्वरूपम् इच्छति, कीदृशं वाक्यस्वरूपं स्वीकरोति, तदा तैः वाक्यलक्षणं कीदृशं क्रियते, क्वापि सूत्राष्टके अष्टाध्याय्यां वा वाक्यस्वरूपं तैः निगदितं न वा, एतावान् विचारः अस्यां पाठशालायां तावत् करणीयः। निगूढः अयं विषयः, निगूढतमे अयम् एतस्मिन् विषये आचार्यस्य भगवतः पाणिनेः तात्पर्यं निगूढातित्तमं निगूढं विद्यते, अत्यन्तं निगूढं विद्यते। मृग्यं तावद् आचार्यस्य तात्पर्यं यत् कीदृशं वाक्यस्वरूपं तैः स्वीकृतं, यदा एतस्मिन् विषये दृष्टिपातं कुर्मः तदा एकं सूत्रं मनसि आगच्छति, वचो शब्दसंज्ञायाम् इति सूत्रं। वचो शब्दसंज्ञायाम् इति सूत्रं किं करोति? एतस्य सूत्रस्य उदाहरणं वाच्यं वाक्यमिति। अशब्दसंज्ञायां वच धातोः रिहलोर्णत् हलन्तात् धातोः णत् प्रत्यये कृते वच य इत्यवस्थायाम् उपधा वृद्धौ वाच्य इत्यवस्थायाम् इदं सूत्रम् आगच्छति। तर्हि एतस्य सूत्रस्य प्रवृत्तौ अप्रवृत्तौ वा रूपद्वयं लक्ष्यद्वयं सिद्ध्यति, एकं वाच्यम् एकं वाक्यं। तर्हि वाच्यशब्दस्य निष्पादनं मूलकार्येण कृतं। तर्हि वाच्यशब्दस्य प्रयोगः अविधेये अर्थे तैः कृतः, अशब्दसंज्ञायां न शब्दसंज्ञा। यदा शब्दस्य संज्ञा बोधकः न भवति तदा वाच्यशब्दस्य प्रयोगः। यदा वाच्यशब्दः शब्दस्य बोधकः न भवति, शब्दगतायाः आन्पूर्व्याः बोधको न भवति, अपितु शब्देन उपस्थापितस्य अर्थस्य अविधेयस्य बोधकः यदा भवति तदा वाच्यशब्दस्य प्रयोगः कर्तव्यः इति सूत्रस्य तात्पर्यं। तर्हि वाच्यार्थः, किन्तु शब्दसंज्ञायां वचो अशब्दसंज्ञायां वाच्यमिति। किन्तु शब्दसंज्ञायां यदि शब्दस्य स्वरूपं तावत् बोधयितुं वक्तुस्तात्पर्यं तदा अनेन सूत्रेण वाच्य इत्यत्र चकारस्य कुत्वं भवति। अशब्दसंज्ञायां कुत्वाभावः, शब्दसंज्ञायां तावत् कुत्वं भवति। तर्हि शब्दसंज्ञायां शब्दस्य तत्तद आन्पूर्वीभूतस्य शब्दस्य संज्ञा इति बोधकं, तत्तद आन्पूर्वीभूतस्य शब्दस्य बोधयितुं यदा अभिप्रेतम् आचार्येण तदा कुत्व घटितं रूपं साधु भवति वाक्यं। तर्हि अवश्यं शब्दगतान्पूर्वीबोधनेच्छायां वाक्यशब्दस्य प्रयोगः, अर्थबोधनेच्छायां वाच्यशब्दस्य प्रयोगः। तर्हि इदं निश्चितं जातं यद् भगवान् पाणिनिः वाक्यस्वरूपम् इच्छति, शब्दः वाक्यमिति इति निश्चितं जातं। तर्हि तस्मात् निश्चितमिदं जातं यद् वाक्यलक्षणम् आचार्यस्य मूलकारस्य मते शब्दः वाक्यम् इति वाक्यस्वरूपम्। अतएव वाक्यपदीय मूलग्रन्थे शब्दपदस्य निवेशः शीर्षके भर्तृहरिणा न कृतः। कथं? यतोहि शब्दखण्डस्य शब्दस्यापि स्वरूपनिर्वचनं प्रथमकाण्डे तैः कृतं, किन्तु काण्डद्वयस्य निर्देशः शीर्षके कृतः। प्रथमकाण्डस्य निर्देशः तैः न कृतः। किं कारणं? कारणम् इदमेव यत् मूलकारः भगवान् पाणिनिः वाक्यस्वरूपम् इच्छति, शब्दः वाक्यं। तर्हि वाक्यपदीय घटक वाक्यशब्देन न केवलं पदसमुदायात्मकस्य वाक्यस्य संकलनं ग्रहणं वा भवति, अपितु शब्दभूतस्य शब्दस्वरूपस्य शब्दात्मकस्यापि वाक्यस्य ग्रहणं भवति। तर्हि वाक्येन शब्दस्यापि ग्रहणं भवति, पदसमुदायस्यापि ग्रहणं भवति इति रीत्या वाक्यपदेनैव प्रथमकाण्डस्य वाक्यकाण्डस्य काण्डद्वयस्य ग्रहणं भवति। तस्मादेव कारणात् वाक्यपदी इति शीर्षके शब्दपदस्य निवेशः तेन न कृतः इति चिन्तितं वर्तते। तर्हि श्रीमद्भिः सर्वैः एवं ज्ञातव्यं भगवतः पाणिनेः तावद् वाक्यलक्षणं विद्यते, शब्दः वाक्यं। पुनः पाणिनि समकालिकः आचार्यः बभूव, सः आचार्यः उवाच वाक्यलक्षणं, तस्य नाम
कात्यायनः तस्य अपरं नाम मन्येऽहं वररुचिः वाक्यकारं वररुचिम् इति आगतं वर्तते। तर्हि वाक्यकारः इत्यस्य तात्पर्यं वार्तिककारः। तर्हि वार्तिककारेण वाक्यस्वरूपं किं तावत् निगदितं तदा तत्रापि ध्यानं देयं। तत् समकालिकः आचार्यः वररुचिः कात्यायनः तेन कात्यायनेन कीदृशं वाक्यलक्षणं कृतं। सर्वप्रथमं वाक्यकाररूपेण व्याकरणसम्प्रदाये यदि कस्यचित् नाम आगच्छति तर्हि तस्य नाम कात्यायनः इति। वररुचिः तस्य मुख्यं नाम कात्यायनीति उपासनया कात्यायनी देव्युपासनया तेषां नाम तावत् व्यवहृतं वर्तते। अतः वररुचिना तावत् प्रथम वाक्यस्वरूपं सर्वप्रथमं तैः निगदितं। तस्मादेव एतस्य मुख्यं नाम वररुचिः इति। तर्हि वररुचिः एव कात्यायनः वररुचिः वाक्यस्वरूपं निर्गदति एक तिङ् वाक्यम् इति प्रथमं व्याकरणसम्प्रदायस्य इदं प्रथमं वाक्यम्। एतस्मात् पूर्वं केनापि एतादृशं वाक्यलक्षणं नैव प्रोक्तं। शब्दः वाक्यम् आचार्येण यदुक्तं तर्हि शब्दतः कण्ठरवेण न उक्तं। शब्द साधुत्व प्रक्रिया माध्यमेन इदं लक्षणं तावत् सिद्ध्यति। किन्तु भगवान् कात्यायनः महान् तपस्वी उपासकः वररुचिः तर्हि सर्वप्रथमं वाक्यस्वरूपं तावत् वदति एक तिङ् वाक्यम् एकं तिङन्तं यस्मिन् साकाङ्क्ष पदसमुदाये भवति तद्वाक्यं तावत् अभिधीयते इति सामान्यं तस्य वार्तिकस्य अर्थः। किन्तु यथा देवदत्तः ग्रामं गच्छति अत्र एक तिङन्त घटितः पदात्मकः शाकाङ्क्षः आकाङ्क्षा योग्यता युक्तः अयं पदसमुदायः तादृशस्य पदसमुदायस्य वाक्यत्वं स्वीक्रियते वररुचिना कात्यायनैः। एवं रीत्या कात्यायनेन तावत् इदं वाक्यलक्षणं प्रोक्तम् एक तिङ् वाक्यं। किन्तु एतादृश एक तिङन्त घटितं यत् तद्वाक्यं यदि एवं लक्षणं स्वीक्रियते तदा पश्य मृगो धावति पचति भवति ब्रूहि ब्रूहि बहूनि वाक्यानि सन्ति येषु येषु वाक्येषु इदं वाक्यलक्षणं न संघटते तिङन्तद्वयस्य सत्वात् एक तिङन्त घटित समुदायस्य सत्वात्। तस्मात् एतस्मिन् लक्षणे भाष्य विरोधाः आगच्छति। तस्मात् एतस्य एक तिङ् वाक्यमित्याकारकस्य वार्तिकभूतस्य वाक्यस्य कश्चन विशिष्टः परिष्कारः उपस्कारश्च करणीयः येन भाष्येण सह विरोधः नागच्छेत्। तर्हि यदि वाक्यस्वरूपं वयं वदामः वाक्यस्य परिष्कारं वयं वदामः तदा अवश्यं तावत् विरोधः नश्यति। एवञ्च तत्र एक तिङ् वाक्यम् इत्यस्य अर्थः एक तिङन्तार्थ विशेष्यता युक्तं यत् पदं तद्घटितं यत् तद्वाक्यम् इति तस्य परिष्कारः। एक तिङन्तार्थ मुख्य विशेषकं यत् तद्वाक्यम् अनेकेषु तिङन्तेषु सत्स्वपि विशेषता एकस्मिन्नेव तिङन्तार्थे तिष्ठति चेत् तदा तदर्थबोधकं यत् तिङन्तं तद्घटितः यः समुदायः तस्य समुदायस्य तत्र वाक्यत्वम् अस्माभिः अङ्गीक्रियते। पश्य मृगो धावति इत्यत्र अत्र अनेकं तिङन्तं किन्तु एकस्मिन्नेव तिङन्तार्थे दृश्य पश्य इति तिङन्तोपस्थापिते पदार्थे सर्वेषां विशेषणत्वम् अस्यैव अर्थस्य विशेष्यत्वं। तर्हि एतस्य पश्यति तिङन्तेन उपस्थापितस्य अर्थस्य विशेष्यत्वात् मुख्यविशेष्यत्वात् मुख्यविशेष्यतावत् यत् पश्यति तिङन्तं तद्घटितं यद् भवति तत्सर्वं वाक्यमिति उच्यते। एतावता पश्य मृगो धावति ब्रूहि ब्रूहि इत्यादौ न दोषः। सुबन्तं हि यथानेकं तिङन्तस्य विशेषणं तथा तिङन्तमप्याहुः तिङन्तस्य विशेषणं। यथा एकस्मिन् तिङन्ते अनेकानि सुबन्तानि विशेषणीभूतानि भवन्ति देवदत्तः काष्ठैः स्थाल्यामोदनं पचति इत्यादौ तथैव तथा तिङन्तमप्याहुः तिङन्तस्य विशेषणं तथैव एकस्मिन् तिङन्ते तिङन्तान्तरमपि विशेषणं भवति। अन्यः तिङन्तार्थः तावत् विशेषणीभूतः पदार्थः भवति। ब्रूहि ब्रूहि पचति भवति। एवं रीत्या तावत् तिङन्तद्वय घटितस्यापि वाक्यस्य वाक्यत्वं सुतरां सिद्धं। यदि एवं भूतम् एक तिङ् वाक्यम् एक तिङन्तार्थ मुख्य विशेषकत्वं यत् तद्वाक्यमिति एवं भूतं लक्षणं परिष्क्रियते एक तिङ् वाक्यम् इत्यस्य तदा
न देवदत्तः ओदनं पचति इत्यादौ अव्याप्तिः, न वा पचति भवति इत्यादौ अव्याप्तिः, न वा ब्रूहि ब्रूहि इत्यादौ अव्याप्तिः, कुत्रापि अव्याप्तिः नास्ति इति कृत्वा इदं लक्षणं सर्वथा सुस्थिरं तिष्ठति। तर्हि लक्षणद्वयं वाक्यस्य आगतम्, एकं शब्दः वाक्यम् इति भगवान् पाणिनिः, एक्तिं वाक्यम् इति कात्यायनः। पुनः कोशे अमरकोशकारः वाक्यस्वरूपं कीदृशं स्वीकरोति? तर्हि अमरकोशकारः कथयति सुप्तिं चयो वाक्यं क्रिया च कारकान्विता इति। अमरकोशकारस्य इदं वाक्यस्वरूपं विद्यते। सुप्तिं चयो वाक्यं क्रिया च कारकान्विता। तर्हि वाक्यस्य लक्षणम् अमरसिंहेन तावत् कृतं सुप्तिं चयो वाक्यं। तर्हि सुबन्तानां तिङन्तानां च यः समुदायः तद्वाक्यं भवति। यथा देवदत्तः ग्रामं गच्छति, त्वया सैतव्यं, त्वया गन्तव्यम् इति सुबन्तानां समुदायः, तत्र क्रिया न दृश्यते। क्रिया इति आख्यातयुक्ता क्रिया तावन्न दृश्यते। त्वया सैतव्यं, त्वया एधनीयं, मया एधनीयम् इत्यादि यानि यानि वाक्यानि सन्ति तानि सर्वाण्यपि वाक्यानि तत्र सुबन्तघटितानि सुबन्तानां समुदायः। तर्हि सुबन्तचयः वाक्यं, तिङन्तचयः वाक्यं, सुबन्ततिङन्तचयः वाक्यम् इति सुप्तिञ्चयः वाक्यम् इति अमरकोशकारस्य तात्पर्यमस्ति। अमरकोशकारः कथयति सुबन्तानां समुदायः वाक्यमिति एकं स्वरूपं, यथा त्वया सैतव्यं, मया गन्तव्यं, सुबन्तानां समुदायः। पुनः तिङन्तानां समुदायः पचति भवति, ब्रूहि ब्रूहि इत्यादि तिङन्तानां समुदायः, एतस्य वाक्यत्वं। पुनः सुबन्ततिङन्तानां समुदायः देवदत्तः ओदनं पचति, एतस्यापि वाक्यत्वं। तर्हि सुप्तिं चयो वाक्यम् इति कथनेन तत्र सर्वं तावत् सिद्ध्यति, किन्तु या क्रिया तत्र भवति त्वया सैतव्यम्, एतदनन्तरं कदाचित् क्रियायाः अध्याहारः क्रियते, या क्रियापदबोधकं यत् सैतव्यमस्ति सा क्रिया कारकान्विता अपेक्षिता। क्रिया च कारकान्विता। यदि तस्याः क्रियायाः तत्तत् साधने अन्वयः नास्ति तदा तस्य वाक्यस्य वाक्यत्वमेव नास्ति। अतः वाक्ये जानि जानि पदानि आगच्छेयुः तेषां तेषां पदानां तावद् आकाङ्क्षा, तत्तद् पदार्थयोग्यता, पदानां सन्निधिः, एतत् सर्वं तावत् समुदितं यदि पदसमुदायः भवति तदैव तस्य वाक्यत्वम्। अतएव न्यायभाष्यकारः अपि वदति, न्यायसूत्रकारः अपि तत्र वदति पदसमुदायः वाक्यमिति। तर्हि न्यायेपि इदं लक्षणमागतं न्यायदर्शने पदसमुदायः वाक्यं। किन्तु केवलं पदसमुदायः इति कथनेन दशदाडिमान् षणपूपाः इत्यादि निराकाङ्क्ष पदसमुदायस्यापि वाक्यत्वं भविष्यति, अतिव्याप्तिः भविष्यति। तस्मात् अर्थ समाप्तौ इति शेषः तत् टीकाकृद्भिः उक्तमिति। तर्हि पदसमुदायः वाक्यम् अर्थसमाप्तौ इति शेषः, अर्थात् निराकाङ्क्ष अर्थसमाप्तौ समर्थं भवति यदि पदसमुदायः तदा अवश्यं तद् वाक्यं वाक्यत्वं लभते। अतः अर्थ परिसमाप्तौ समर्थं यः पदसमुदायः तदेव वाक्यम् इति वाक्यलक्षणं न्याय दर्शनेषु तावदागच्छति। अर्थसमाप्तौ समर्थं पदसमुदायः वाक्यम् इति कृत्वा तल्लक्षणं तावत् सम्पद्यते। एवं रीत्या अमरकोशकारेण यद्वाक्यलक्षणं कृतं, पाणिनिना यद्वाक्यलक्षणं कृतं, कात्यायनेन यद्वाक्यलक्षणं कृतं, एवं रीत्या बहूनि वाक्यलक्षणानि अत्र शीर्षके तावत् अस्मिन् पाठ्यांशे यस्यां पाठशालायां तावत् लक्षणानि अस्माभिः विचारितानि, अधीतानि। अग्रे यदि विचारं कुर्मः, विचारयामः, तदा अवश्यम् अस्माकं पुरतः महान् आचार्यः, दर्शनाचार्यः, दर्शनचिन्तकः भर्तृहरिः तावत् अस्माकं दृष्टौ आगच्छति। तैः किमुक्तं वाक्यस्वरूपविषये? तैरुक्तम् आख्यातशब्दः संघातो जातिः संघातवर्तनी एको अनवयवः शब्दः क्रमो बुद्ध्यनुसंहृतिः इति वाक्य काण्डे तैः अष्टविधानि वाक्यानि तावत् उक्तानि। तर्हि सर्वप्रथमं तैरुक्तम् आख्यातशब्दः संघातः जातिः संघातवर्तनी इति वाक्यलक्षणं तावत् कृतम्। आख्यातशब्दः
संघातः जातिः संघातवर्तनीति पद्यव्याख्यावसरे अस्माभिः कल्पयामः यत् तेषाम् आचार्याणाम् अयम् आशयः यत् आख्यातशब्दः आख्यातं वाक्यमिति। तर्हि आख्यातशब्दः वाक्यम् इति भर्तृहरिणा तावत् प्रथमं वाक्यलक्षणं तैः कृतं, द्वितीयं वाक्यलक्षणं तेषां मते संघातः वाक्यं, तृतीयं तावद् वाक्यलक्षणं तेषां मते संघातवर्तनी जातिः वाक्यं, चतुर्थं तावद् वाक्यलक्षणम् एको अनवयवः शब्दः वाक्यं, पंचमं तावत् तेषां मते वाक्यलक्षणं क्रमः वाक्यं, षष्ठ वाक्यलक्षणं बुद्ध्य अनुसंहृतिः तावद् वाक्यं, सप्तमं वाक्यलक्षणं क्रमः वाक्यं, अष्टमं तावद् आद्यपदं वाक्यं, पृथक् साकांक्ष सर्वपदं वाक्यम् इत्यादि रीत्या अष्टौ तावद् वाक्यलक्षणानि तैः स्वीकृतानि। एवं रीत्या आख्यातशब्दः वाक्यमिति प्रथमं तैः भर्तृहरिणा वाक्यलक्षणम् आख्यातशब्दः संघातः। तर्हि प्रथमं तैः वाक्यलक्षणं कृतम् आख्यातशब्दः वाक्यं, द्वितीयं तावद् वाक्यलक्षणं तैः कृतं संघातः वाक्यं। क्रमानुसारं तावत् संक्षेपेण विचारः अस्माभिः क्रियते। तर्हि आख्यातशब्दः वाक्यमिति कथनेन आख्यातपदस्य प्रयोगः कस्मिन् अर्थे तैः कृतः, यतोहि आख्यातस्य क्वचित् प्रयोगः धातौ मिलति, आख्यातस्य क्वचित् प्रयोगः तिङि मिलति, आख्यातस्य क्वचित् प्रयोगः धातु तिङ् घटिते तिङन्ते मिलति। तर्हि आख्यातः शब्दः वाक्यमिति एतद् वाक्यघटक आख्यातपदप्रयोगः कस्मिन् अर्थे आचार्येण कृतः इति विचारः तावत् कर्तव्यः। तिङन्ते कृतः, तिङि कृतः, धातौ वा कृतः। यदि धातौ क्रियते तदा भूधातुः वाक्यं स्यात्, किन्तु तथा न समीचीनं, न तावद् व्यवहारः भूधातुः इति वाक्यं। यदि तिङ् क्रियते तर्हि ति इति वाक्यं स्यात्, तथापि व्यवहारः नास्ति। अतः अवश्यम् आचार्यस्य भर्तृहरेः तात्पर्यं यत् तिङन्ते तावद् आख्यातपदस्य प्रयोगः तैः कृतः, तस्मात् यत् तिङन्तं पचतीति तेषां मते वाक्यं। किन्तु केवल पचतीति वाक्यम् आख्यातशब्दः वाक्यम्, आख्यातश्चासौ शब्दः आख्यातशब्दः तदेव वाक्यं। तर्हि पचतीत्याकारकः यः आख्यातशब्दः तदेव वाक्यमिति उच्यते। तर्हि केवल पचतीत्यस्यापि वाक्यत्वम् आगच्छेत्, किन्तु भर्तृहरेः इदं तात्पर्यं तत्र नास्ति। आख्यातशब्दः वाक्यमिति कथनेन पचतीत्याकारक आख्यातस्य प्रयोगे क्रियायाः प्रयोगः तत्क्रिया तावद् तत्क्रिया संबद्ध यावन्ति साधनानि सन्ति तावतां सर्वेषां साधनानामपि तत्र अध्याहारः क्रियते। तेन अध्याहारेण कारकाणां साधनानाम् अध्याहारेण यत् आख्यात शब्द घटित समुदायः भवति तस्यैव समुदायस्य वाक्यत्वं तैः अभिप्रेतम् इति रीत्या तैः अष्टविकल्पाः उपस्थापिताः वाक्यस्य। एवं क्रमेण तत्र अस्माभिः वाक्यस्फोटः अत्र अधीतः। पुनश्च अयमपि वाक्यस्फोटः तावद् अखंड सकंड भेदेन द्विविधः तावद् वर्तते। अखंडमपि वाक्यं भवति, सखंडमपि वाक्यं भवति। अखंड वाक्यपक्षे तत्र पदानि न सन्ति, पदेषु तावद् वर्णाः न सन्ति। एकम् अखंड वाक्यम्। अखंड परिकल्पनायां बीजं तावत् किमस्ति लोकव्यवहारः। न हि लोकः पदानि अनुभूय पदे प्रकृति प्रत्यय प्रयोगम अनुभूय वाक्य व्यवहारः आहोषित लोकः तत्सर्वम् अवयवम् अनुभूय न हि वाक्यं तावत् प्रयुङ्क्ते लोकः, अपितु वाक्ये पदानि प्रकृति प्रत्यय भागम् अननुभूय केवलं वाक्यं तावत् प्रयुङ्क्ते कार्यार्थं लोकः। तस्मात् लोकबलात् अखंडस्यापि वाक्यस्य परिकल्पना अस्माभिः व्याकरणशास्त्रे कृता। अखंडमपि वाक्यं भवति। अखंडवाक्य परिकल्पनायां भर्तृहरिः कथयति, वारंवारम् अहं कथयामि, पदे वर्णाः न विद्यन्ते वर्णेषु अवयवाचन वाक्यात् पदानाम् अत्यन्तं प्रविवेको न कश्चन इति रीत्या। तर्हि वाक्यस्फोटस्य
तावद्वैविध्यम् आचार्येण प्रतिपादितम्। एकः सखण्डः वाक्यस्फोटः, अपरः अखण्डः वाक्यस्फोटः। एवं क्रमेण अस्माभिः यत्र पठितः भर्तृहरिदृष्टिः उपस्थापिता। भर्तृहर्याचार्याणां मते अष्टौ तावद् वाक्यस्य लक्षणानि अस्माभिः अधीतानि क्रमशः। कोशकारेण यद्वाक्यलक्षणं कृतं तदपि अस्माभिः अधीतम्। एवञ्च तत्र न्यायशास्त्रे यद्वाक्यलक्षणमागतं पदसमुदायः समर्थमर्थसमाप्तौ इति शेषः, तदपि वाक्यलक्षणम् अस्माभिः अधीतम्। आचार्यस्य पाणिनेः वाक्यस्य रूपे किं तात्पर्यं तदपि अस्माभिः अधीतम्। एवं क्रमेण बहूनि वाक्यानि अस्माभिः तत्र अधीतानि। तर्हि एवं रीत्या तत्र वाक्यस्फोटः अस्माभिः स्वीकृतः, वाक्यस्फोटश्च अधीतः। अयं वाक्यस्फोटः आदौ एव अस्माभिः तावत् प्रतिपादितः यत् सर्वतो भावेन अयं स्फोटः प्रबलः, सर्वतो भावेन अयं स्फोटः प्रधानः, लोके एतस्यैव सर्वत्र व्यवहारः इति धिया प्रधानीभूतस्य स्फोटस्य अध्ययनम् अत्र अस्माभिः कृतं। सर्वेपि भवन्तः साधुवादार्हाः धन्यवादार्हाः इत्युक्त्वा अहं विरमामि। धन्यवादाः।